श्रीगुरुभ्यो नमः। देहार्थयोगः शिवयोः सश्रेयांसि तनोतु वः, दुष्प्रापमपि यत्स्मृत्या जनः कैवल्यमश्नुते। त्रिविधान्यपि दुःखानि यदनुस्मरणात् नृणां, प्रयान्ति सद्यो विलयं तं स्तुमः शिवमव्ययम्। पतञ्जलिमुनेरुक्तिः काप्यपूर्वा जयत्यसौ, पुं प्रकृत्योः वियोगोऽपि योगयित्रितो यया। जयन्ति वाचः फणिभर्तुः आन्तरस्फुरत्तमस्तोम इशाकरत्विषः, विभाव्यमाना सततं मनांसि याः सतां याः सतां सदानन्दमयानि कुर्वते। एवं मङ्गलाचरणं विधाय समाधिपादस्य पूर्वं पूर्वव्याख्यानावसरे समाधिपादस्य प्रथमं सूत्रं व्याख्यातम्, अथ योगानुशासनम् इति प्रथमं सूत्रम्। अथ अथेति मङ्गलं सूच्यते, अधिकारश्च। अस्य शास्त्रस्य समाप्तिं यावत् योगानुशासनम् अधिकृतं बोद्धव्यम् इति सूत्रार्थो वर्णितः। तत्र योगः नाम समाधिः। समाधेः योगरूपस्य लक्षणं, तस्य भेदाः, विभागाः, उपायाः, साधनानि, फलानि अस्मिन् शास्त्रे निरूप्यन्ते इति प्रतिपादितम्। एवञ्च अस्य शास्त्रस्य विपाद्यो विषयः योगः। न केवलं महोदय म्यूट् आल् कृतम्, साधनसहितस्य योगस्यैव अत्र विषयत्वं प्रतिपादितम्। एवञ्च पूर्वस्मिन् सूत्रे विषयः प्रतिपादितः, अस्य शास्त्रस्य किमपि न श्रूयते महोदय। फलं प्रतिपादितम्। इदानीम् आरब्धं, नेट्वर्क् क्लेशः आसीत् तद् 10 सेकेण्ड्स् यावत्। प्रथमसूत्रेण अस्य शास्त्रस्य विषयः प्रतिपादितः, विषयः केवलं निर्दिष्टः, अर्थात् प्रथमसूत्रेण उद्दिष्टः अर्थः प्रतिपादितः, नाम्ना तस्य सङ्कीर्तनं कृतं, नाम्ना सङ्कीर्तितस्य विषयस्य अधुना स्वरूपं निरूप्यते। अत एव तत्र को योगः इति प्रश्नः, आकाङ्क्षा जायते। अथ योगानुशासनम् इति प्रथमसूत्रस्य पठनानन्तरं को योगः इति, को योगस्य स्वरूपं किम् इति जिज्ञासायां सत्यां तत्र को योगः इत्याह इति जिज्ञासायाम् आह। किमाह? योगश्चित्तवृत्तिनिरोधः इति द्वितीयं सूत्रम्। एवञ्च तत्र को योगः, तत्र तस्मिन् पूर्वस्मिन् सूत्रे योगस्य निर्देश सति, नाम्ना सङ्कीर्तने सति, को योगः इति जिज्ञासायाम् आह। उत्तरं तदौ, किम् उत्तरं? योगश्चित्तवृत्तिनिरोधः इति द्वितीयं सूत्रम्। एवञ्च द्वितीयसूत्रस्य, महोदय एतत् करोतु, पुनः म्यूट् आल् क्रियते। अतः द्वितीयसूत्रं
प्रवर्तते योगश्चित्तवृत्तिनिरोधः इति सूत्रम्। तत्र अस्य सूत्रस्य वृत्तिः आरभ्यते, वृत्तिः चित्तस्य निर्मलसत्त्वपरिणामरूपस्य व्याः वृत्तयः अङ्गाङ्गिभावपरिणामरूपाः तासां निरोधः, निरोधो नाम निरोधस्य अर्थः एतावत्पर्यन्तम् उच्यते, यो लयः इति पर्यन्तम्। एवञ्च निरोधः इत्यस्य अर्थः बहिर्मुखतया परिणतिविच्छेदात् अन्तर्मुखतया प्रतिलोमपरिणामेन स्वकारणे लयः इत्यर्थः, निरोधशब्दस्य अयमर्थः। सः योगः इत्याख्यायते। पश्यतु, अत्र योगश्चित्तवृत्तिनिरोधः इति सूत्रम्। चित्तस्य अत्र चित्तवृत्तिनिरोधः इत्यत्र चित्तस्य वृत्तयः वृत्तीनां निरोधः इति व्याख्यानम्। अर्थात् इदं पदं समस्तं पदम्। अस्मिन् समस्ते पदे त्रीणि पदानि सन्ति, चित्तं वृत्तिः निरोधः इति। कथं विग्रहवाक्यं करणीयं? चित्तस्य वृत्तयः चित्तवृत्तयः चित्तसम्बन्धिवृत्तयः इत्यर्थः। चित्तवृत्तीनां निरोधः चित्तवृत्तिनिरोधः, एवञ्च चित्तवृत्तिनिरोध एव योगः। योगः इत्याख्यायते इत्यस्ति, तत्तु अध्याहृतं पदं। सूत्रे यत् पदं न दृश्यते तत्पदम् अध्याह्रियते। एवञ्च अस्य सूत्रस्य समग्रा वृत्तिः का भवति इत्युक्ते, चित्तस्य वृत्तयः याः तासां निरोधः एव योगः इति आख्यायते इति अस्य सूत्रस्य समग्रं रूपम्। पश्यन्तु, चित्तस्य, चित्तशब्दस्य कोऽर्थः? चित्तं किं भवति इत्युक्ते, सामान्यरूपेण चित्तशब्दस्य निरूपणमत्र क्रियते। यतः योगदर्शनं प्रमेयदृष्ट्या साङ्ख्यमताश्रितं भवति, साङ्ख्यमते सर्वे पदार्थाः गुणत्रयपरिणामरूपाः भवन्ति, सर्वे पदार्थाः। यतः समग्रं जगत् त्रिगुणात्मकं भवति, त्रिगुणात्मकस्य प्रकृतिरूपस्य उपादानस्य प्रधानस्य परिणामरूपाः इमे पदार्थाः भवन्ति। प्रकृतिर्नाम प्रधानशब्देन उच्यमानायाः प्रकृतेः त्रिगुणस्वरूपत्वं भवति, सत्त्वं रजः तमः इति। गुणाः इति कस्यचिद् वस्तुनः धर्माः इति न बन्तव्यम्। गुणो नाम तस्य अवस्थाविशेषः, सत्त्वरूपेण द्रव्यस्य अथवा वस्तुनः तत्त्वस्य अवस्थाविशेष एव सत्त्वमित्युच्यते। तस्यैव अर्थस्य, तस्यैव प्रमेयस्य अथवा तत्त्वस्य अवस्थाविशेषः रजः इत्युच्यते, अवस्थाविशेषान्तरं तमः इत्युच्यते। यदा एतासाम् अवस्थानां त्रिगुणानामपि साम्यं भवति, वैषम्यं न भवति, तदानीं प्रकृतिः इति तस्य तत्त्वस्य नाम। अर्थात् साम्यावस्था, गुणत्रयसाम्यावस्था प्रकृतिः। यदा च एतेषां गुणानां वैषम्यावस्था जायते, वैषम्येण एतेषां गुणानां परस्परं यदा अभिसम्बन्धो जायते, तदा प्रकृतिः इति नोच्यते, अपि तु विकृतिः इत्युच्यते, विकारः जायते। यथा यदि सप्तगुणाधिक्येन ईषत्तमोगुणयोजनेन ईषद्रजोगुणयोजनेन च यदा च परिणामः जायते, तदानीं तस्य महत्तत्त्वम् इत्युच्यते। महत्तत्त्वात् तमोगुणाधिक्येन अहङ्कारतत्त्वं जायते, अहङ्कारतत्त्वात् सत्त्वगुणाधिक्येन पुनः इन्द्रियाणि जायन्ते। यतः सत्त्वम् इति तु प्रकाशकं भवति, रजः इति तु प्रवर्तकं भवति। किम् अयं ग्रन्थेतरविषयः? ग्रन्थेतरविषयः किमर्थमुच्यते? तत् एतत् सर्वं ज्ञातव्यं भवति। तस्मात् सत्त्वरजस्तमोगुणाः ये गुणाः भवन्ति, ते गुणाः एव प्रकृतेः विकृतेश्च
कारणभूताः भवन्ति. प्रकृतिविकृतिपरिणामः अनेन कारणे सप्तगुण सत्त्वरजस्तमोगुणानां वैषम्यकारणादेव भवति इति तु साङ्ख्यमततत्त्वं. तत्त्वत्वं निधाय अत्र परिणामरूपस्य चित्तं तावत् कस्यचित् परिणामः. कस्य परिणामः? अहङ्कारतत्त्वस्य परिणामः चित्तं. तत्र विशिष्य यद्यपि परिणामः तथापि निर्मलसत्त्वं यदस्ति तत्र अधिकं भवति इत्यतः निर्मलसत्त्वपरिणामरूपस्य चित्तरुचित्तस्य इत्युक्तम्. एवञ्च चित्तम् इति यदस्ति यत् प्रमेयं यत् तत्त्वं तत् कस्यचित् तत्त्वस्य विकृतिः, अहङ्कारतत्त्वस्य विकृतिः. अहङ्कारतत्त्वे यत् सत्त्वमस्ति तस्य सत्त्वस्य सत्त्वस्य आधिक्येन यः परिणामः जातः सः परिणामः चित्तम् इत्युच्यते. तस्मात् निर्मलसत्त्वपरिणामरूपस्य चित्तस्य इत्युक्तम्. किमर्थम् एतदुक्तम् इत्युक्ते चित्तं भवति प्रकाशकं भवति, तत्र ज्ञानं जायते, तत्र प्रकाशो जायते. चित्तं बहु वेगेन चरति, चित्तं चरति इत्यतः चित्तम् अत्यन्तं लघु भवति. तस्मात् तत्र तमः तमांशः तमोंशः अथवा रजोंशः न्यूनः एव भवति, अपि सत्त्वम् अधिकं भवति इति कृत्वा निर्मलसत्त्वपरिणामरूपस्य चित्तस्य इति व्याख्यानं कृतम्. एवञ्च एतादृशचित्तस्य याः वृत्तयः एवञ्च चित्तस्यापि याः वृत्तयः भवन्ति अवस्थाविशेषाः कालभेदेन, ताः अपि चित्तपरिणामरूपाः भवन्ति. चित्तस्य परिणामः ते, एवञ्च चित्तमेव वृत्तिरूपेण परिणमते. एवञ्च वृत्तयः काः भवन्ति इत्युक्ते अग्रे चित्तवृत्तीनां तत्र विशिष्य चित्तवृत्ति ध्वनिः स्थगितः, नेट्वर्क् क्लेशः इति मन्ये. उच्यते अर्धनिमेषं यावत् न श्रुतं महोदय, नेट्वर्क् क्लेशात्. इदानीं श्रूयते वा? सम्यक् श्रूयते. अग्रे गच्छामि. चित्तस्य निर्मलसत्त्वपरिणामरूपस्य याः वृत्तयः अङ्गाङ्गिभावपरिणामरूपाः, यतः ये परिणामाः सन्ति चित्तस्य नाना अवस्थाविशेषाः रूपाः परिणामाः भवन्ति, ते परिणामाः वृत्तिशब्देन उच्यन्ते. ते परस्परम् अङ्गाङ्गिभावं प्राप्नुवन्ति, तदपि अहम् अग्रे वर्णयामः. अङ्गाङ्गिभावो नाम किञ्चित् मुख्यं भवति, किञ्चित् अङ्गं भवति, किञ्चित् अङ्गी भवति. एवम् अङ्गाङ्गिभावेन चित्तचित्तम् अङ्गी भवति. वृत्तयः अङ्गरूपाणि अङ्गरूपाः भवन्ति. अङ्गाङ्गिभावरूपेण ये परिणामाः जायन्ते तादृशपरिणामपरिमाणरूपाः वृत्तयः, तासां चित्तवृत्तीनां निरोधः. निरोधः नाम वयं किं कुर्मः? जलस्य निरोधः, वायोः निरोधः इत्युक्ते किं कुर्मः? वायुः यदा बन्धनेन निरुद्धः भवति तदानीं वायुनिरोधः इत्युच्यते. यथा वायुम् अन्तः श्वासकोशे निरुद्ध्य इत्युक्ते एवं श्वास उच्छ्वास निश्वासौ निरुद्ध्य, अर्थात् नासिकां बन्धयित्वा निरोधः कृते, सः निरोधः इति लोके प्रसिद्धः. परन्तु तादृशः निरोधः अत्र नाभिप्रेतः. एवं वृत्तयः यथा स्थगिताः भवन्ति, वृत्तिपरम्परा यथा नष्टा भवति, तथा वृत्तीनां निरोधः चित्तस्थित्तेषु जायमानायाः वृत्तिपरम्परायाः निरोधः स्थगनं निरोधः नास्ति. अपि तु निरोधो नाम स्वकारणे लयः, अर्थात् चित्तं कारणं भवति. वृत्तयः चित्तस्य परिणामरूपाः कार्यरूपाः भवन्ति.
चित्तं कारणं वृत्तिः कार्यरूपं कार्यरूपा एवञ्च कार्यरूपायाः वृत्तेः अथवा कार्यरूपायाः वृत्तिपरम्परायाः कारणे स्वकारणे चित्ते लयः एवञ्च वृत्ति वृत्तयः तावत् स्वकारणे लीना भवन्ति इत्यर्थः कः इत्युक्ते चित्तमात्रम् अवशिष्यते इत्यर्थः एवञ्च चित्तवृत्तीनां स्वकारणे चित्ते यः लयो जायते स एव अत्र निरोधशब्देन उच्यते किमर्थं लयो जायते इति चेत् बहिर्मुखतया परिणतिविच्छेदात् अन्तर्मुखतया प्रतिलोमपरिणामेन स्वकारणे लयो जातः इत्यर्थः वस्तुतः किमर्थं वृत्तयः जायन्ते इत्युक्ते चित्तं यदा बहिर्मुखं जायते इन्द्रियद्वारा बहिरागच्छति बहिरायाति इदानीं विषयस्पर्शेन चित्तं तदाकारतां प्राप्नोति एवञ्च परिणामः वृत्तिपरिणाम चित्तपरिणामो जायते वृत्तयः जायन्ते यथा च जलं स्वपात्रात् बहिरागत्य पात्रान्तरं प्रविश्य तदाकारतां प्राप्नोति तथा चित्तमपि इन्द्रियद्वारा बहिर्निर्गत्य विषयसंस्पर्शेण विषयाकारतां प्राप्नोति तेन तत्र वृत्तिः जायते इति सामान्यतो अवगमनम् एवञ्च यदा चित्तं बहिर्मुखं भवति तदानीं वृत्तयो जायन्ते नानावृत्तयः जायन्ते बहिर्मुखतया परिणतिविच्छेदात् यदा च बहिर्मुखत्वं न भवति इन्द्रिय चित्तस्य तदानीं परिणतिविच्छेदो जायते परिणामविच्छेदो जायते परिणामस्य भङ्गो जायते अन्तर्मुखतया तदा च अन्तर्मुखं जातं चित्तं प्रतिलोमपरिणामेन तद्विरुद्धपरिणामः जातः तद्विरुद्धपरिणामेन किं जायते स्वकारणे चित्ते तस्ते तासां वृत्तीनां लयो जातः तस्मात् चित्तवृत्तीनां स्वकारणे लयः यः जातः तेन चित्तवृत्तीनां निरोधो जातः इति भवति एवञ्च चित्तस्य निर्मलसत्त्वपरिणामरूपस्य तत्त्वस्य याः वृत्तयः परिणामाः तासां वृत्तीनां निरोधः स्वकारणे लयः एव योगः इत्युच्यते समाधिः इत्युच्यते एवञ्च समाधिः तदानीमेव जायते यदा च मनोवृत्तयः चित्तवृत्तयः चित्ते लीना भवन्ति चित्तमात्रम् अवशिष्यते एवञ्च यदा च चित्तमात्रं तत्त्वरूपेण अवशिष्यते तदानीं योगो जायते इत्यर्थः स च निरोधः सर्वासां चित्तभूमीनां चित्तभूमीनामिति तत् अन्यथा मुद्रितं चित्तभूमीनामिति वक्तव्यं चित्तभूमीनां चित्तभूमीनां सर्वप्राणिनां धर्मः कदाचित् कस्याञ्चित् भूमौ आविर्भवति एवञ्च इदानीं स च निरोधः तादृशः योगः निरोधो नाम योगः योगो नाम समाधिः सर्वासां चित्तभूमीनां सर्वप्राणिनां धर्मः कदाचित् भूमौ आविर्भवति तत्र चित्तभूमिशब्दः अस्माभिरवगन्तव्यः अद्य किञ्चित् कठिनं भाति यतः नैके विषयाः अग्रे यदा स्पष्टाः भवन्ति चित्तभूमयः चित्तस्य भूमयः चित्तभूमयः काश्चित् भवन्ति क्षिप्तं मूढं विक्षिप्तम् एकाग्रं विरुद्धं चित्तस्य भूमयः अवस्थाविशेषाः भवन्ति अत्र उक्तं पश्यन्तु चित्तभूमयः काः भवन्ति इत्युक्ते चित्तं मूढं विक्षिप्तं चित्तमिति प्रथमं मूढमिति द्वितीयं विक्षिप्तमिति तृतीयम् एकाग्रमिति चतुर्थं निरुद्धमिति पञ्चमम् एताः अवस्थाविशेषाः अवस्था परिणामाः न भवन्ति एते अवस्थाविशेषाः एकैकस्यामपि अवस्थायां नैकाः वृत्तयः जायन्ते तथा चिन्तनीयम् इदानीं कस्यचित् चित्तभूमिः विक्षिप्तमिति चिन्तितां कस्यचित् पुरुषस्य चित्तस्य अवस्थाविशेषः क्षिप्तं भवति तत् यदा क्षिप्तं भवति तदानीं नैकाः वृत्तयः जायन्ते एवं मूढ अवस्थायामपि नैकाः वृत्तयः जायन्ते विक्षिप्तायामपि अवस्थायां नैकाः वृत्तयः जायन्ते एवम् एकाग्रावस्थायामपि एवं जायते तत्र
क्षिप्तं रजसा क्षिप्तं किं मूढं किम् अनन्तरं विक्षिप्तं किम् इति अस्माभिः प्रश्नः क्रियते. एवञ्च चित्तस्य अवस्थाविशेषः क्षिप्तमित्युच्यते. कीदृशः कीदृशी अवस्थाविशेषः कीदृशः सोऽयम् अवस्थाविशेषः इति चेत् तत्र उच्यते तत्र क्षिप्तं क्षिप्तं रजसः उद्रेकात् अस्थिरं भवति. बहिर्मुखतया सुखदुःखादिविषयेषु विकल्पितेषु व्यवहितेषु वा रजसा प्रेरितं भवति. क्षिप्तम् इति चित्तस्य अवस्थाविशेषः रजोद्रेकेण जायते. रज उद्रेकेण रजसः गुणस्य उद्रेकेण जायते. अत एव पश्यन्तु रजसः उद्रेकात् अस्थिरं भवति. अस्थिरं नाम चञ्चलं भवति इत्यर्थः. यस्य मनः क्षिप्तं भवति सः अत्यन्तं चञ्चलो भवति. एवञ्च चित्तस्य अवस्थाविशेषः क्षिप्तमिति. किमर्थं तथा चञ्चलं भवति अस्थिरं भवति इत्युक्ते रजोगुणस्य उद्रेकात्. तत्र रजोगुणेन चित्ते सर्वदा क्रिया जायते, चाञ्चल्यं जायते, स्थिरं न भवति. तस्मात् रजोगुणः यतः रजोगुणः चोदकः प्रेरकः प्रवर्तकः प्रवृत्तिं जनयति तस्मात् मनः रजोगुणकारणात् क्षिप्तावस्थायाम् अस्थिरं चञ्चलं भवति इत्यर्थः. तेन चञ्चल्यकारणेन तद् बहिर्मुखं भवति. सर्वदा इन्द्रियद्वारा बहिर्मुखमेव गच्छति. यदा च बहिर्मुखेन गच्छति बहिर्मुखतया गच्छति तदानीं सुखदुःखादिविषयेषु विकल्पितेषु व्यवहितेषु वा रजसा प्रेरितं भवति. झटिति किं जायते इदं सुखसाधने वा दुःखसाधने वा विषये अत्यन्तं दूरस्थे विषये समीपस्थे विकल्पितेषु विषयेषु वा. विकल्पितेषु नाम बुद्ध्या विकल्पितेषु इत्यर्थः. इदं मदीयम् इदं सुखम् इदं दुःखम् इति विषयेषु विकल्पितेषु विषयेषु. किमर्थमित्युक्ते सर्वदा किं भवति यत्किमपि वस्तु सुखम् इति भावः यः अस्ति तत् अस्माकं मनसि विकल्पितः भावः. यथा उदाहरणं सुदर्शनमहोदय म्यूट् करोति वा सर्वा म्यूट् आल् क्रियते. पुनः म्यूट् आल् क्रियते. कनकवल्ली भगिनी म्यूट् क्रियताम्. महोदय सिद्धम्. ओम् मानसी म्यूट् आल् क्रियताम्. सिद्धम्. काफी पेयं सुखम् इदं पेयं दुःखम् अर्थात् इदम् अनुकूल अनुकूलप्रतिकूलभावः एव सुखं दुःखमिति व्यवह्रियते. यच्च अनुकूलं भवति तत् सुखमिति भाति. यच्च प्रतिकूलं भवति तत् दुःखमिति भाति. एवञ्च सुखदुःखादिविषयेषु विकल्पितेषु व्यवहितेषु वा रजसा प्रेरित वस्तुतः ते विषयाः अत्यन्तं दूरे भवन्ति. तेषां संस्पर्शो न भवति चित्तसंस्पर्शो न भवति. तथापि व्यवहितेषु मनसा विकल्पितेषु सुखदुःखादिविषयेषु रजसा चित्तं प्रेरितं भवति. क्षिप्तं चित्तं प्रेरितं भवति. तत्र गत्वा तत्स्पर्शं करोति. एवञ्च तत् तस्य स्वभावः वर्णितः. तादृशस्य क्षिप्तचित्तस्य क्षिप्तभूमेः क्षिप्तभूम्यवस्थायां विद्यमानस्य चित्तस्य स्वरूपम् अत्र वर्णितं. तच्च कस्य तादृशं चित्तं भवति इत्युक्ते तच्च सदैव दैत्यदानवादीनां. ये दैत्याः भवन्ति ये दानवाः भवन्ति तेषां चित्तभूमिः सर्वदा क्षिप्तरूपा भवति. अत एव ते सर्वदा रजसा अवरुद्धाः रजसा प्रेरिताः सर्वत्र सुखदुःखादिविषयेषु निरन्तरं प्रवर्तमानाः दैत्याः दृश्यन्ते. अन्येषां तावत् मानवानां तावत् सर्वदैव क्षिप्तं न भवति. कदाचित् क्षिप्तं
कदाचित् मूढं कदाचित् विक्षिप्तं भवति. एवञ्च दैत्यदाव दानवादीनां तु सदैव क्षिप्तं भवति. तदेकम् उदाहरणं दत्तं. द्वितीया भूमिः मूढमिति. यदा चित्तं मूढं भवति तदानीं तमोगुणस्य उद्रेको जायते इत्यर्थः. तमसः उद्रेकात् कृत्याकृत्यविभागमन्तरेण क्रोधाधिभिः विरुद्धकृत्येष्वेव नियमितं भवति तं चित्तं चित्तं. कृत्याकृत्यविभागमन्तरेण वस्तुतः इदं कृत्यम् इदम् अकृत्यम् इति कर्मसु विभागः भवति. विवेको जायते इदं मे कृत्यम् इदम् अकृत्यम् इदं न कार्यम् इति विवेकः मनसि जायते. परन्तु तद्विवेकमन्तरेण तद्विभागमन्तरेण केन कारणेन तथा विभागो न जायते? क्रोधाधिभिः गुणैः. यतः तमसः उद्रेकात् मनसि चेतसि क्रोधादयः जायन्ते. क्रोधः लोभः मदः मत्सरः इत्यादयो भावाः उद्रिक्ताः भवन्ति. तेन कारणेन विरुद्धकृत्येष्वेव नियमितं भवति. अकृत्येषु विरुद्धकृत्येषु कर्तव्य अकर्तव्यकर्मसु एव नियमितं भवति मनः. तादृशं मनः अथवा तादृश अवस्था अथवा तादृशी भूमिः चित्तस्य भूमिः मूढम् इत्युच्यते. तच्च सदैव रक्षःपिशाचादीनां राक्षसानां पिशाचादीनां च सदैव तादृशं मनः तादृशं चित्तं भवति, मूढचित्तं भवति. यतः तेषां तमोरूपत्वात् चित्तस्य. तर्हि मनुष्याणां कदाचित् क्षिप्तं भवति, कदाचित् मूढं भवति. यदा च मनुष्या मानवाः क्रोधाधिभिः निरुद्धा भवन्ति, क्रोधाधिभिः आक्रान्ता भवन्ति, तेषां मनः तद् आक्रान्तं भवति, तदानीं चित्तं मूढमिति ज्ञातव्यम्. यदा च क्षिप्तम् मनः क्षिप्तं भवति तदानीम् अस्माकं मनः सर्वदा बहिर्मुखतया व्यवहितेषु विषयेषु प्रेरितं भवति इत्यपि द्रष्टव्यम्. तृतीया भूमिः भवति चित्तस्य, अवस्थाविशेषो भवति चित्तस्य विक्षिप्तम्. विक्षिप्तं तु सत्त्वोद्रेकाद्वैशिष्ट्येन परिहृत्य सुदुःखसाधनं सुखसाधनेष्वेव शब्दादिषु प्रवृत्तम्. तत्र सत्त्वोद्रेकः द्रष्टव्यः. विक्षिप्तावस्थायां चित्ते सत्त्वोद्रेकः जायते, सत्त्वगुणोद्रेकः जायते. तेन दुःखसाधनं परिहृत्य, दुःखसाधनं त्यक्त्वा, यद्दुःखसाधनं भवति तत्र इदं दुःखसाधनमिति स्पष्टं ज्ञायते इत्यतः तद्दुःखसाधनं परिहृत्य सुखसाधनेष्वेव, केवलं सुखसाधनेषु विषयेषु शब्दादिषु, ते कीदृशशब्दरूपगन्धादिषु विषयेषु प्रवृत्तं भवति विक्षिप्तं मनः. तत्र सत्त्वोद्रेकः इति कथनेन सत्त्वगुणः उद्रिक्तो जातः, परन्तु अन्यगुणानां तत्र संस्पर्शो नास्ति इति न मन्तव्यम्. मूढ अवस्थायामपि सत्त्वरजसी वर्तेते. क्षिप्तावस्थायामपि रजसः उद्रेकेपि अन्यगुणयोः अपि संस्पर्शः वर्तते एव. एवं विक्षिप्तावस्थायामपि सत्त्वोद्रेके सत्यपि अन्यगुणयोरपि तत्र संस्पर्शः अवश्यमस्त्येव. एवम् अत एव एवञ्च तच्च सदैव देवानां तादृशं विक्षिप्तं चित्तं तावत् देवानां भवति. देवाः सर्वदा विक्षिप्ताः भवन्ति. केवलं सुखे लोलुपाः भवन्ति, सुखसाधनेषु मनः प्रवृत्तं भवति इत्यतः विक्षिप्तं भवति तेषां देवानां चित्तम्. एतदुक्तं भवति. एवञ्च इदानीं चित्तस्य त्रिविधाः अवस्थाः उक्ताः. त्रिविधाः अवस्थाः चित्तस्य भूमयः भवन्ति.
एवञ्च अवस्थाविशेषाः भूमिशब्देन उच्यन्ते. भूमिः नाम यथा भूमिः सर्वाश्रयो भवति तथा एकैकस्य चित्तस्य एतादृशः अवस्थाविशेषः भूमिशब्देन उच्यते. तस्यां भूमौ एव वृत्तयः नानावृत्तयः जायन्ते. यथा एकस्यां क्षेत्रविशेषे एकस्यां भूमौ क्षेत्रविशेषे बीजावापेन नाना अङ्कुराः जायन्ते तथा मूढक्षिप्तविक्षिप्तादिषु अवस्थाविशेषेषु क्षेत्रविशेषेषु उक्तानि बीजानि तथा अङ्कुररूपेण जायन्ते. ताः एव वृत्तयः इत्युच्यन्ते. एवञ्च वृत्तिः भिन्ना भवति एवं भूमिः भिन्ना भवति. भूमिः अवस्थाविशेषः, चित्तस्य अवस्थाविशेषः. एवञ्च इदानीं त्रिधा भूमिः वर्णिता, क्षिप्तं मूढं विक्षिप्तम् इति. एतदुक्तं भवति. रजसा प्रवृत्तिरूपं तमसा परापकारनियतं सत्त्वेन सुखमयं चित्तं भवति. अत्र पश्यन्तु, यदा रजसा रजोगुणेन आक्रान्तं चित्तं भवति तदानीम् उद्रेकेण प्रवृत्तिरुपजायते चित्ते. सर्वदा प्रवर्तते मनः. यदि मनः भवतां सर्वथा विषयेषु जागृतं, सत् प्रवृत्तं भवति, अत्यन्तम् इतस्ततः विषयेषु परिभ्रान्तं भवति चेत् मनः रजोगुणेन विशिष्टमस्ति इति अस्भवद्भिः चिन्तनीयम्. यदा च परोपकारादिषु विषयेषु मनः प्रवर्तते चेत् तदानीं तमसा आवृतमिति चिन्तनीयम्. यदा च सत्त्वोद्रेकः जायते मनसि तदानीं सुखं भवति, सुखमयं चित्तं भवति. एताः तिस्रः चित्तावस्थाः, एताः तिस्रः अपि चित्तावस्थाः समाधौ अनुपयोगिन्यः. एवञ्च एतासु अवस्थासु चित्ते समाधिर्नोपजायते. एवञ्च एतासु भूमिषु, एतासु अवस्थासु चित्ते याः वृत्तयः जायन्ते ताः वृत्तयः समाधोपयोगिन्यः, समाध्यनुकूलाः, योगानुकूलाः न भवन्ति. एवञ्च एताः भूमयः, एताः अवस्थाः चित्तस्य समाधौ अनुपयोगिन्यः इत्यतः एताः सर्वाः त्यक्तव्या भवन्ति. एताः तिस्रः चित्तावस्थाः समाधौ अनुपयोगिन्यः. एकाग्रनिरुद्धरूपे द्वे च सत्त्वोत्कर्षाद्यथोत्तरमवस्थितत्वात् अवस्थितत्वात् समाधौ उपयोगं भजेते. एवं तर्हि पञ्चसु चित्तभूमिषु चित्तभूमिद्वयम्, अन्तिमं चित्तभूमिद्वयं यथा अत्र उक्तं, मूढं क्षिप्तं मूढं विक्षिप्तं परिहाय त्यक्त्वा एकाग्रं निरुद्धमिति यद्वयं, तद्वयं योगावस्थायाः योगस्य समाधेः उपायभूते भवतः. एकाग्रनिरुद्धरूपे द्वे च सत्त्वोत्कर्षात्, तत्र सत्त्वोत्कर्षः जायते, सत्त्वोद्रेकः न जायते अपि तु सत्त्वोत्कर्षः जायते. पूर्व यथा च सत्त्वोद्रेकः यदा जायते तदानीं मनः विक्षिप्तं भवति. सत्त्वोत्कर्षेण एवञ्च अन्ययोः गुणयोरपेक्षया सत्त्वगुणस्य प्रभावातिशयेन यथोत्तरमवस्थितत्वात् समाधौ उपयोगं ते द्वे रूपे भजेते. सत्त्वादिक्रमव्युत्क्रमे तु अयमभिप्रायः. द्वयोरपि रजस्तमसोः अत्यन्तहेयत्वेऽपि एतदर्थं रजसः प्रथमोपादानम्. यावन्न प्रवृत्तिर्दर्शिता तावन्न निवृत्तिः, तावन्निवृत्तिः न शक्यते दर्शयितुमिति द्वयोः व्यत्ययेन प्रदर्शनं, सत्त्वस्य तु एतदर्थं पश्चात् प्रदर्शनम् इति तस्य उत्कर्षेण उत्तरे द्वे भूमि योगोपयोगिन्यौ इति. अत्र अयम् इदानीम् एतावत्पर्यन्तं सूत्रव्याख्यानं कृतं. किं सूत्रव्याख्यानं कृतं? चित्तवृत्तिनिरोधः इत्यत्र चित्तस्य सत्त्वरूपस्य, तत्र यद्यपि चित्तस्य पञ्चभूमयः भवन्ति, पञ्चसु भूमिषु
भूमित्रयं परिहाय भूमिद्वयकाले अन्ते यद् भूमिद्वयमस्ति तत्काले तदवस्थायां वृत्तीनां यः निरोधो जायते स्वकारणे लयो जायते सः एव योगशब्देन समाधिशब्देन उच्यते एवञ्च एकाग्रावस्थायां तथा निरुद्धावस्थायाम् एकाग्रावस्थायां तथा निरुद्धावस्थायां चित्तस्य वृत्तिलयो यः जायते वृत्तीनां स्वकारणे लयो यः जायते स एव योगशब्देन समाधिशब्देन उच्यते इति एतावत्पर्यन्तं प्रतिपादितम्। इदानीं तत्र एकः प्रश्नो भवति, अत्र यद्यपि क्षिप्तं मूढं विक्षिप्तम् एकाग्रं निरुद्धम् इति कश्चित् क्रमः स्वीकृतः चित्तभूमीनां निरूपणे, तत्र एषः प्रश्नो जायते, क्षिप्तमिति प्रथमं रजोगुणः किमर्थं? रजोगुणविशिष्टतया या अवस्था चित्तस्य भवति सा अवस्था प्रथमं निरूपिता, तदनन्तरं मूढं, तदनन्तरं विक्षिप्तमिति सत्त्वगुणः। वस्तुतः कश्चित् क्रमः स्वीकर्तव्यः, प्रथमं सत्त्वगुणः, तदनन्तरं रजोगुणः, तदनन्तरं तमोगुणः इति क्रमः वा आश्रयणीयः, अथवा उत्कर्षेण स्वीकृत्य प्रथमं तमोगुणः वक्तव्यः, तेन मूढमिति प्रथमं वक्तव्यं, तदनन्तरं क्षिप्तमिति वक्तव्यं, तदनन्तरं विक्षिप्तमिति वक्तव्यम्। एवञ्च इदानीं विक्षिप्तं क्षिप्तं मूढमिति वा वक्तव्यम्, अथवा मूढं क्षिप्तं विक्षिप्तम् इति वा वक्तव्यं? किमर्थम् एवं क्रमभङ्गः कृतः अत्र? प्रथमं क्षिप्तमिति, तदनन्तरं मूढमिति, मध्ये तमोगुणाधिक्येन मूढमिति, तदनन्तरं विक्षिप्तमिति सत्त्वगुणाधिक्येन इति क्रमभङ्गः किमर्थं कृतः इति जिज्ञासा जायते। जिज्ञासा अवगता वा? कस्यापि प्रश्नः अस्ति वा? चत्वारिंशत् निमेषानां निर्बन्धो नास्ति अद्य। तर्हि अयं क्रमभङ्गः किमर्थं कृतः इति जिज्ञासायां सत्याम् उत्तरं ददाति। पश्यत, अत्र उत्तरे अग्रे एकाग्रं निरुद्धमिति सत्त्वगुणप्रकर्षेणैव द्वे भूमिः भवतः, द्वे अवस्थे भवतः, एकाग्रमिति सत्त्वगुणेन, अनन्तरं निरुद्धमित्यपि सत्त्वगुणेनैव भवति। तस्मात् ततः पूर्वं यदुच्यते तत्तु सत्त्वगुणाधिक्येन, सत्त्वगुण उत्कर्षेण, सत्त्वगुण गुणस्य सत्त्वगुणस्य उद्रेकेण या अवस्था जायते सा अवस्था, अत्र विक्षिप्तमिति या अवस्था उक्ता सा समीचीना। यतः अयं क्रमः द्रष्टव्यः, अत्रापि सत्त्वगुणप्राधान्यम्, अत्र सत्त्वगुणोत्कर्षः, अत्रापि सत्त्वगुणस्य उत्कर्षतमत्वं सिद्ध्यति। अयं क्रमः सत्त्वगुणस्य प्राधान्येन अन्ते विक्षिप्तम् एकाग्रं निरुद्धम् इति यदुक्तं तत् सम्यगेव अस्ति। ततः पूर्वं प्रथमं मूढमिति वक्तव्यं, तदनन्तरं क्षिप्तमिति वक्तव्यं, किमर्थं क्रमभङ्गः अत्र अनयोर्मध्ये कृतः इति प्रश्नो जायते। तत्र प्रथमं समाधानं वक्तव्यं। तदर्थम् उच्यते, रजसा प्रवृत्तिरूपं तमसा अपरापकारनेतं सत्येन सुखमयं चित्तं भवति, एताः तिस्रः चित्तावस्थाः समाधौ अनुपयोगिन्यः, एकाग्रनिरुद्धरूपे द्वे सत्त्वोत्कर्षात् यथोत्तरम् अवस्थितत्वात् समाधौ उपयोगं भजन्ते। सत्त्वादिक्रमं व्युत्क्रमे, सत्त्वादिक्रमं परित्यज्य व्युत्क्रमेण निरूपणे अयमभिप्रायः। कः अभिप्रायः इत्युक्ते, द्वयोरपि रजस्तमसोः अत्यन्तहेयत्वम् अस्ति। प्रथमं यदुक्तं क्षिप्तं मूढमिति, अनयोः अवस्थयोः रजस्तमसोः प्रभावः भवति, रजस्तमगुणयोः प्रभावेण एते द्वे अवस्थे उत्पन्ने भवतः। तर्हि रजस्तमसोः योगदृष्ट्या, समाधिदृष्ट्या अत्यन्तहेयत्वं भवति, ते द्वे अवश्यं त्यक्तव्ये हेये भवतः। तद्द्वयोरपि अत्यन्तहेयत्वेपि तत्र रजसः प्रथमोपादानं कृतं। किमर्थम् इत्युक्ते, एतदर्थं रजसः प्रथमम् उपादानं, यावत् प्रवृत्तिः न दर्शिता तावत् निवृत्तिरपि न शक्यते दर्शयितुम्। यद्यपि तत्र
प्रथमं प्रवृत्तिः तदनन्तरं निवृत्तिर्जायते. प्रथमं निवृत्तिः तदनन्तरं प्रवृत्तिस्तु कुत्रापि न जायते. तस्मात् यावत्पर्यन्तं प्रथमं निवृत्तिः प्रवृत्तिः नैव दर्शिता भवति तावत्पर्यन्तं निवृत्तिः तत् प्रवृत्तेर्निवृत्तिः या जायते निवृत्तिः दर्शयितुं न शक्यतः. रजोगुणेन रजोगुणस्य उद्रेकेण या प्रवृत्तिः मनसि जायते तां प्रवृत्तिं प्रथमं दर्शयितुं प्रथमं क्षिप्तम् इति क्षिप्तभूमेः प्रथमं निरूपणं कृतं. तदनन्तरं प्रवृत्तिदर्शनार्थं दर्शनानन्तरं तमोगुणेन तमोगुणस्य उत्कर्षेण तमोगुणस्य उद्रेकेण या निवृत्तिः जायते मनसि निवृत्तिर्जायते सा निवृत्तिः द्वितीयत्वेन निदर्शिता. एवञ्च प्रथमं प्रवृत्तिः तदनन्तरं निवृत्तिः इति आकाङ्क्षाक्रमेण दर्शयितुमेव अत्र अयं क्रमः व्यत्यस्तः क्रमव्यत्ययेन उक्तः. यावन्न प्रवृत्तिर्दर्शिता तावत् निवृत्तिः न शक्यते दर्शयितुम् इति कारणेन द्वयोः क्षिप्तमूढयोः व्यत्ययेन क्रमव्यत्यासेन प्रदर्शनं निरूपणं. सत्त्वस्य किमर्थम् अन्ते निरूपणं कृतम् इति चेत् सत्त्वस्य तु एतदर्थं पश्चात् प्रदर्शनं यत् तस्य उत्कर्षेण उत्तरे द्वे भूमि उत्तरे ये द्वयम् इत्युक्ते एकाग्रनिरुद्धभूमि एकाग्रं निरुद्धम् इत्येतद्वये भूमि उपयोगि योगा योगोपयोगिन्यौ इति दर्शयितुम् अत्र क्रमभङ्गः कृतः विक्रमेण निरूपणं कृतम् इति द्रष्टव्यम्. अनयोः द्वयोः एकाग्रनिरुद्धयोः भूम्योः यः चित्तस्य एकाग्रतारूपः परिणामः सः योगः इत्युक्तं भवति. तत्र अनयोः द्वयोः अर्थात् एकाग्रनिरुद्धयोर्मध्ये एकाग्रनिरुद्धयोर्मध्ये भूमयोः मध्ये यः चित्तस्य एकाग्रतारूपः परिणामः चित्रं यदा एकाग्रं भवति तादृशी अवस्थाया भवति तादृशी अवस्थापि योगशब्देनैव उच्यते सपरिणामः योगः. अनन्तरम् एकाग्रे मनः बहिर्वृत्तिः न भवति बहिर्वृत्तयः नैव जायन्ते एकाग्रावस्थायां. यतः मनः एकाग्रं भवति तदानीं बहिः न गच्छति बहिर्मुखं न भवति. तस्मात् बहिर्मुखवृत्तयः याः भवन्ति ताः वृत्तयः मनसि न जायन्ते बहिर्वृत्तिनिरोधो जातः. तदनन्तरञ्च द्वितीयावस्थायां निरुद्धावस्थायां निरुद्धे च सर्वासां वृत्तीनां सर्वेषां संस्काराणाञ्च प्रविलयो जातः. एवञ्च द्वितीयावस्थायाम् अन्तर्वृत्तयः याः जायन्ते अन्तःसंस्काराश्च ये सन्ति तेषाञ्चापि प्रविलयः सञ्जायते निरुद्धावस्थायां तथा च केवलं चित्तमात्रम् अवशिष्यते इत्यनयोः अनयोरेव भूम्योः योगस्य सम्भवः. एवञ्च एकाग्रेपि योगः जायते निरुद्धेपि योगः जायते. अनयोः भेदः कः इत्युक्ते एकाग्रे बहिर्वृत्तिनिरोधः जायते निरुद्धे अन्तर्वृत्तिनिरोधः जायते इत्येवं क्रमेण वृत्तिनिरोधः अर्थात् वृत्तीनां स्वकारणे लयः अर्थात् चित्तमात्रस्य अवस्थानं चित्तस्य वृत्तयो न जायन्ते अपि तु चित्तमात्रावस्थानं यत्र भवति तत्र योगः जायते समाधिर्जायते इति योगस्य सम्भवः इति चित्तभूमिं स्वीकृत्य चित्तभूमिनिरूपणपूर्वकं वृत्तिका व्याख्याकारेण निरूपणं कृतं तद्निरूपणद्वारा योगः चित्तवृत्तिनिरोधः चित्तस्य वृत्तीनां निरोधः स्वकारणे लयः यः सः योगः अर्थात् चित्तमात्रावस्थानम् इति यः भवति स एव योगः स एव समाधिः इति योगलक्षणम् आदौ योगस्वरूपलक्षणम् आदौ निरुक्तम् इति द्वितीयं सूत्रम्. तदर्थमेव एतद्व्याख्याय अहम् उपसंहरामि. तदा तस्मिन् काले यस्मिन् काले योगो जातः अर्थात् यस्मिन् काले चित्तस्य वृत्तयः नैव जाताः अर्थात् चित्तवृत्तयः स्वकारणे लीनाः चित्तमात्रम् अवस्थितं तदानीं द्रष्टुः चेतनस्य स्वरूपे अवस्थानं स्वरूपेण अवस्थानं स्वरूपमात्रं तिष्ठति तत्र किमपि नावशिष्यते
तस्मात् द्रष्टुः पुरुषस्य तस्मिन् काले स्वरूपे चिन्मात्रतायाम् अवस्थानं स्थितिर्भवति इति तस्य स्वरूपवर्णनं स्पष्टं कृतम्। दशवादने समापयामः खलु, अष्टनिमेषाः अवशिष्यन्ते, एकघण्टा भवति इत्यतः। एवम् एवं तेन एतावता प्रबन्धेन मया किं व्याख्यातं, योगः कीदृशः इति, योगस्वरूपं किं निरूपितं, तस्य फलरूपेण किं जायते इति अत्र दर्शितम् अस्मिन् सूत्रे। इदानीं सूत्रकारः चित्तवृत्तिनिरोधपदानि व्याख्यातु कामः। प्रथमं चित्तपदं व्याचष्टे, चित्तम् इति किम् इति चिष्टे सम एतत् सूत्रेण, तदानीं सुष्ठुस्वरूपे अवस्थानम् इति सूत्रेण चित्तशब्दस्य व्याख्यानं करोति। किं चित्तम् इति चेत्, यदा द्रष्टुः पुरुषस्य तस्मिन् काले स्वरूपमात् चिन्मात्रतायाम् अवस्थानं भवति, तदानीं सा तदवस्थानं यद्भवति तदानीं चित्तमात्रम् अवशिष्टिष्ठति, चित्तमात्रं तिष्ठति, तदेव चित्तं भवति। अयमर्थः विवेकख्यातेः चित्संक्रमाभावात् कर्तृत्वाभिमाननिवृत्तौ प्रोच्छन्नपरिणामायां बुद्धौ आत्मनः स्वरूपेणावस्थानं स्थितिर्भवति। एषा पङ्क्तिः अत्यन्तं दुर्घटा इव भाति, अत्यन्तं शनैश्शनैः पठनीयं। कथमित्युक्ते पश्यन्तु, आत्मनः एतावत् आत्मनः अर्थात् चिद्रूपस्य आत्मनः स्वरूपेण अर्थात् अन्यतत्त्व असंस्पर्शेण हरि ओम् क्षम्यताम्, दोषेण शेर् कृतं, स्थगयामि। एवं वा, अन्येन केनचित् कृतं, इदानीं तद् निष्कासितं, हा अनुसृतम्। आत्मनः स्वरूपेण अर्थात् अन्यतत्त्वाम् असंस्पर्शेण अवस्थानं नाम स्थितिः भवति। वस्तुतः आत्मनः स्वरूपेण अवस्थानं नाम किम् इत्युक्ते, तत्र बुद्धौ आत्मनः प्रतिफलनं जायते। आत्मा बुद्धिसंस्पर्शं त्यजति चेत् सर्वथा मुक्तो जायते। आत्मनः बुद्धेश्च स्पष्टविवेको यदा जायते, तदानीं बुद्धेः अदर्शनेन आत्मा मुक्तो भवति। परन्तु बुद्धौ आत्मा यदा प्रतिफलति, तदानीं बन्धः संसारावस्था भवति। यावत्पर्यन्तं बुद्धिरूपे आदर्शे, बुद्धिरूपे चित्तरूपे आदर्शे आत्मा स्वात्मानं पश्यति, तावत्पर्यन्तं बुद्धिपरिणामः जायते इत्यतः तदावत्पर्यन्तं वस्तुतः संसारः इति तत्त्वम्। परन्तु यदा च बुद्धौ नानाविकाराः जायन्ते, चित्तेपि नानाविकाराः जायन्ते, तदानीं तादृशचित्तपरिणामकारणतः आत्मन्यपि कर्तृत्वादिभ्रमाः जायन्ते, तदर्थम् अवश्यम् आत्मा क्लिश्यति, दुःखितो भवति। यदा च आत्मा स्वरूपेण आत्मानं पश्यति, किमपि अन्यत् न पश्यति बुद्धौ, तदानीं स्वरूपावस्थानम् इत्युच्यते। मुक्त्यावस्था न भवति एषा, अपि तु स्वरूपेण अवस्था भवति। एषा अवस्था केवलं चित्तस्य यदा वृत्तयः चित्ते लीना भवन्ति, चित्तमात्रं तिष्ठति तदानीं, तदेव उच्यते उत्पन्नविवेकख्यातेः चित्संक्रमाभावात् कर्तृत्वाभिमाननिवृत्तौ, अर्थात् अयं कर्ता, अहं कर्ता, अहं भोक्ता इत्याद्यभिमाननिवृत्तिर्जायते। कदा निवृत्तिर्जायते इत्युक्ते विवेकख्यातिः, यदा विवेको जातः, स्पष्टविवेको जातः, बुद्धौ चित्ते केऽपि परिणामाः न जायन्ते, विवेकः जातः, तदानीं चित्संक्रमाभावात् चितः आत्मनः चिद्रूपस्य चित्तस्य च मध्ये संक्रमो नास्ति, संस्पर्शो नास्ति, तेन कारणेन कर्तृत्वाभिमानाभावात्
प्रोच्छन्नपरिणामायां तत्र परिणामः न भवति, बुद्धौ परिणामः न जायते। प्रोच्छन्नः परिणामः यस्यां बुद्धौ, प्रोच्छन्नपरिणामायां बुद्धौ आत्मनः स्वरूपेण अवस्थानं यद्भवति तद्भवति चित्तस्य चित्तस्य अवस्था। एवञ्च तदा चित्तम् एषा एव अवस्था चित्तम् इत्युच्यते। एवं चित्तस्य व्याख्यानं बहु क्लिष्टकरं। चित्तम् इत्युक्ते सापि एका अवस्था भवति। चित्तम् इति भवति खलु तत्तत्त्वं पृथक् न भवति, बुद्धितत्त्वमेव चित्तम् इत्युच्यते। बुद्धितत्त्वं चित्तं कदा भवति इत्युक्ते यदा च आत्मा स्वरूपेण अवतिष्ठते तदानीं बुद्धितत्त्वं चित्तम् इत्युच्यते। बुद्धितत्त्वं किमर्थं तत् चित्तं भवति इत्युक्ते तदानीं केऽपि परिणामाः नैव जायन्ते, विवेकः सञ्जातः, चित्सङ्क्रमो नास्ति, कर्तृत्वाभिमानः अपि आत्मनि न भवति, तदानीं चित्तमित्यवस्थानं जायते। तदानीं द्रष्टुः पुरुषस्य तस्मिन् काले स्वरूपे चिन्मात्रतायाम् अवस्थानम् अवस्थितिर्भवति। स्वस्मिन् आत्मनि अन्यगुणाः चित् बुद्धिगुणाः नैव प्रतिफलन्ति, तस्मात् कर्तृत्वं वा भोक्तृत्वं वा नैव अनुभूयते। तादृशी अवस्था चित्तपदेन उच्यते। एवं तादृशस्य चित्तस्य अन्याः भूमयः भवन्ति, एकैकस्यां भूमौ नानावृत्तयः भवन्ति। तादृशानां वृत्तीनां यः निरोधः स्वकारणे लयः, सः योगो भवति इति भवद्भिः अवगन्तव्यम्। एतावदुक्त्वा अहम् अद्यतनस्य व्याख्यानस्य व्याख्यानस्य उपसंहारं करिष्यामि, उपसंहारं करोमि। ये केऽपि प्रश्नान् प्रष्टुमिच्छन्ति चेत् प्रष्टुमर्हन्ति। एकनिमेषः अवशिष्टः। ओं शं। प्रश्नान् प्रष्टुं कृपया रेज् हेण्ड् क्रियतां जूम् द्वारा। प्रथमः अमोघ वडेयर् महोदय, उच्यताम्। अमोघ वडेयर् महोदय पृष्ठतो जातः। द्वितीयः दीपेश महोदय, नीलेश महोदय। महोदय, बुद्ध आत्मनः स्वरूपनवस्थानं स्थितिर्भवति इत्यत्र बुद्ध आत्मनः बुद्धेः बहिर्प्रवृत्ति इति स्थिरा भवति। आत्मनः पश्यतु, आत्मा तावत् आत्मा इति तत्त्वं न भवति, आत्मा पुरुषो भवति, बुद्धिः तत्त्वं भवति। बुद्धितत्त्वेन सह आत्मनः यदा संस्पर्शो जातः, तादात्म्यं गृहीतं चित्सङ्क्रमकारणतः, चित्तस्य चितः सङ्क्रमणं, चित्ते चितः, चिति चित्तस्य, परस्परं धर्मसङ्क्रमः यदा जायते तदानीं तादात्म्यभावः जायते। तेन कारणेन तत्त्वे बुद्धितत्त्वे या यत् कर्तृत्वं तत् आत्मनि सङ्क्रान्तं भवति, आत्मनि विद्यमानं चैतन्यं बुद्धौ सङ्क्रान्तं भवति। यद्यपि तत्र आत्मनि चैतन्यमस्ति, तच्चैतन्यम् आत्मनः धर्मः, सः धर्मः बुद्धेः सङ्क्रान्तं भवति, सङ्क्रान्तो भवति बुद्धौ। बुद्धौ विद्यमानः कर्तृत्वरूपः भोक्तृत्वरूपः धर्मः आत्मनि सङ्क्रान्तो भवति। एवं परस्परं धर्मसङ्क्रान्तिर्जायते, स एव संसारः, स एव संसारः। अर्थात् चित्तस्य सङ्क्रान्त अवस्था इति संसारः कथ्यते। एवम् आत्मनि आत्मनः चित्ते बुद्धौ सङ्क्रान्त्यवस्थाया भवति, स संसारः भवति, स एव संसार, सा एव संसारावस्था। धन्यवादः महोदय, धन्यवादः महोदय। द्वितीयः भावना भगिनी। भावना, भावने पृच्छतु। हरि ओम्, श्रूयते? इदानीं श्रूयते। आम्, ये भगवत्
ये भगवत भक्ताः भवन्ति तेषां चित्त अवस्था कीदृशी भवति इत्युक्ते ते निरुद्ध अवस्थायां भवन्ति अथवा एकाग्र चित्तः भवन्ति कीदृशा भवन्ति तथा निर्णयो नास्ति भगवद्भक्ताः अपि नानावस्था तेषां चित्तभूमिः तावत् नाना एव भवति तत्र एवं स्पष्टनिरूपणं शक्यते परन्तु एतत् स्पष्टम् उदाहरणं दत्वा कथयतु यथा च ते भजनं कुर्वन्ति तदानीं का अवस्था यथा च ते सर्वथा भगवती भगवती लीनास्सन्तः लोकं विस्मरन् तदानीं का अवस्था एवं स्पष्टरूपेण प्रष्टव्यम् अन्यथा भक्ताः तावत् नानावस्थासु भवन्ति तेषाम् अवस्था क्षिप्तमपि भवितुम् अर्हति यदा च पूजादिकं कुर्वन्ति क्षिप्तं भवति यदा च तेऽपि लोकव्यवहारे श्रुताश्चेत् मूढं भवति निद्रां कुर्वन्ति मूढावस्था भवति अस्तु धन्यवादः महोदय सुचित्रा भगिन्याः अपि प्रश्नः अस्ति श्रीवत्स क्षम्यतां श्रीवत्स महोदय Okay, I will ask in English only. Are you able to hear me? Yes, yes, yes. So you said, sir, Muda is Krodha Lakshana. So Krodha Kamayesha Krodhayesha Rajoguna Samudbhavaha karke Gita mein hai. So how can Krodha be a Muda Tamoguna Lakshana? So I'm confused on that particular point you said. Satyam, satyam. Pashyatu. तत्र तमसः उद्रेकात् कृत्याकृत्य विभागमन्तरेण इत्यस्ति तत्र वस्तुतः मूढ अवस्थायां क्रोधो जायते इत्यस्य अर्थः क्रोधः तमोगुणकारणतः भवति इति नोक्तं तत्र तमोगुणकारणेन कृत्याकृत्य विभागो न जायते इत्युक्तम् इदं कृत्यम् इदम् अकृत्यम् इति विवेकः नास्ति मूढकारणे मोहकारणे एवञ्च तमसः उद्रेकात् विवेकः नश्यति विवेकः नश्यति यदा विवेको नष्टः तदानीं रजोगुणकारणेन क्रोधादयः जायन्ते यतः क्रोधादिगुणाः प्रवर्तकाः भवन्ति तस्मात् रजोगुणेनैव जायन्ते परन्तु तेषां किमर्थं जायते इत्युक्ते विवेकः नास्ति अन्यथा विवेकः वर्तते खलु विवेकः क्रोधं शमयति अविवेकः क्रोधं जनयति अविवेकस्य कारणं तमसः उद्रेकः अत्र वाक्येपि स्पष्टमस्ति तमसः उद्रेकात् प्रत्याकृत्यविभागम् अन्तरेण तदनन्तरं क्रोधादिभिः अनन्तरं क्रोधः तावत् रजोगुणस्यैव Okay, sir. One more question. Actually, Rajas, Tamas and Sattva cannot remain close to each other. When you are telling that there's a akrama, between all these three, Muda, Chipta and Vichipta. So I was also thinking that Tamas, then Sattva, Rajas, then Sattva. So but we said first Rajas, then Tamas and then Sattva. So there is some challenge in that order. तदेव अत्र प्रष्टं वस्तुतः तदेव भवता यत् पृष्टं तदेव पृष्ट्वा तमेव प्रश्नं पृष्ट्वा समाधानं किमुक्तं प्रथमं प्रवृत्तिः दर्शनीया तदनन्तरं निवृत्तिः मूढं तावत् निवृत्तं भवति निवृत्तिः प्रदत्तेः पूर्वं दर्शयितुं न शक्यते तस्मात् प्रथमं प्रवृत्तिः दर्शिता तदनन्तरं निवृत्तिः दर्शिता इति क्रमः आकाङ्क्षक्रमः उक्तः थैंक यू सर Next, Suchitra Prasad. Namaste, Mahodaya. Namaste. Sattva Utkarsha Yoho Artha Bedaha Kaha. Samichina Prashnaha. Pashyatu, Sattva Udreko Nama, Sattva Gunasya, Anya Guna Apekshaya, Anya Guna... अन्यगुणौ अभिभूय सत्त्वगुणः स्वयं यदा तिष्ठति परिणामं जनयति तदानीम् उद्रेकः अभिभवनं नाम किं भवति इदानीम् उदाहरणं पश्यतु कक्षायां बालकाः बहवः भवन्ति एकः बालकः स्वयमेव सः
अन्यान् सर्वान् किमपि अकृत्वा स्वयमेव उत्कृष्टो भवति, सः उत्कृष्टः, सः अङ्कान् स्वयं श्रमेण अङ्कान् प्राप्नोति. परन्तु कथञ्चित् अन्येषाम् अङ्कान् न्यूनीकृत्य स्वयम् उत्कृष्टम् अनुभवति तद् उद्रेकः. यथा च सः अन्ये यदा उत्तरं यच्छन्ति तेषाम् उत्तरं यथा गुरोः श्रुतं न स्यात् तथा किमपि कृत्वा अन्यान् कथञ्चित् अभिभूय तेषां तूष्णीम् उपावेश्य स्वयमेव उत्तरं दत्त्वा अहमेव नायकः इति कथयति चेत् तत् उद्रेकः, तदानीम् अन्येषाम् अभिभवो जातः. परन्तु यदा च उत्कर्षो जातः तस्य अन्यगुणयोः अभिभवनं नास्ति, अन्यगुणयोः प्रकाशनं तत्र भवति एव, तथापि एतस्य उत्कर्षो जायते. तस्य स्वस्य गुणोत्कर्षः, स्वस्य परिणामग्रहणपूर्वकं गुणोत्कर्षः यदा जातः तदानीम् उत्कर्षः. उत्कर्षस्य उद्रेकस्य अयं भेदः, उद्रेके अन्यगुणयोः अभिभवनमस्ति, उत्कर्षे अन्यगुणयोः अभिभवनं नास्ति, परन्तु अन्यगुणौ सर्वथा लीनौ जातौ, तेषां तत्र स्थानमेव नास्ति, तथा जातम्, अयं भेदः. अस्तु महोदय, धन्यवादः. अग्रिमः हरिमहोदयेन. श्रूयते महोदय? श्रूयते. अत्र पाठान्तरमेकं पठितं मया. चित्तस्य अन्तःकरणस्य वद्यमाना या वृत्तयः तासां निरोधः निर्वर्तनञ्च योगः इत्यर्थः इति कथितं तेन. एतत् पूरकमेव अस्ति वा? श्रूयते? वर्केडि महोदय, पुनः वदामि महोदय. प्रायः महोदयस्य इण्टर्नेट् मध्ये क्लेशः. एवं वा? प्रतीक्षां कुर्मः. अस्तु. वर्खेडि महोदय, श्रूयते वा? नैव, लेफ्ट् इति वदति. ओहो हो, तदेव. सः दूरवाणीद्वारा प्रविष्टवान् आसीत् अद्य, तस्य 4G द्वारा, अतः क्लेशाय इति पूर्वमेव उक्तं. महोदय, तर्हि पाठान्तरम् अस्मिन् गणे शक्यते वा विवरणं कर्तुं? चर्चा तु शक्या एव, किन्तु इदानीं समापयामः, आचार्यो नास्ति. अस्तु, अन्यत्र. धन्यवादः सर्वेषाम्, इदानीं समापयामः.